प्यारे भक्तों, कभी कभी जीवन की राह इतनी कठिन हो जाती है कि लगता है जैसे सब कुछ रुक गया हो। धन की कमी, रोगों का बोझ, कामों में विघ्न और चारों ओर निराशा। ऐसे समय में इंसान टूट जाता है। लेकिन याद रखिए, श्याम जी का नाम अंधेरी रात में दीपक की तरह है, जो हर अंधकार को मिटा देता है। मैंने भी अपने जीवन में कठिनाइयां देखी, हर ओर तंगी, कर्ज और अपमान झेलना पड़ा। पर जब मैंने मन से बाबा श्याम जी को पुकारा और उनका नाम जपना शुरू किया, तो धीरे धीरे सब बदल गया। जहां रास्ते बंद थे, वहां नए अवसर मिलने लगे। जहां बीमारी थी, वहां सेहत लौट आई। जहां गरीबी थी, वहां समृद्धि का द्वार खुल गया। आज मेरा जीवन खुशियों से भरा है, और इसका श्रेय केवल और केवल बाबा श्याम जी की कृपा को जाता है। साथियों, यदि आप भी मन से विश्वास के साथ उनका नाम जपेंगे, तो आपके जीवन से हर संकट दूर होगा, कर्ज मिट जाएगा, रोग हटेंगे और शांति व समृद्धि आपके द्वार पर आएगी। वीडियो को लाइक और चैनल को सब्सक्राइब करो। आइए पूरे विश्वास के साथ मिलकर करते हैं, श्याम जी का चमत्कार जाप करते हैं। ॐ विजयस्यां नमः। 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 ॐ विजयस्यां नमः।
ॐ विजयस्यां नमः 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 ॐ
नमः ॐ विजयस्यां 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 नमः
ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः
ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ
विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजय
विजयस्यां नमः ॐ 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 विजयस्यां नमः
ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः
ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ
नमः ॐ विजयस्यां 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 नमः
ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः
ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः
ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ विजयस्यां नमः ॐ
नमः